अथ साधनपादः तपस्वाध्याय ईश्वरप्रणिधानानि क्रियायोगः समाधि भावनार्थः क्लेश तनूकरणर्थश्च अविद्यास्मिता रागद्वेष अभिनिवेशाः क्लेशाः अविद्या क्षेत्रमुत्तरेषां प्रसुप्ततनु विच्छिन्नो धाराणाम् अनित्या शुचि दुःखानात्मसु नित्यशुचि सुखात्मख्यातिरविद्या दृग्दर्शन शक्त्योरेक आत्म एव अस्मिता सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तथारूढो अभिनिवेशः ते प्रतिप्रसव हेयाः सूक्ष्माः ध्यानहेया तद्वृत्तयः क्लेशमूल कर्माशयो दृष्टादृष्ट जन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः ते ह्लादपरिताप फलाः पुण्यापुण्य हेतुत्वात् परिणामताप संस्कार दुःखैर्गुणवृत्ति विरोधाश्च दुःखमेव सर्वं विवेकिनः हेयं दुःखम् अनागतं द्रष्टुदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रिय स्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्ग अर्थं दृश्यं विशेषाविशेष लिङ्गमात्राणि लिङ्गानि गुणपर्वाणि द्रष्टा दृशिमात्र शुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रतिनष्टं मप्यनष्टं तदन्य साधारणत्वात् स्वस्वामी शक्त्योः स्वरूपो पलब्धि हेतुः संयोगः तस्य हेतुरविद्या तदभावात् संयोगभावो हानं तदृशेः कैवल्यं विवेकख्यातिरविप्लव हानोपायः तस्य सप्तदा प्रान्तभूमिः प्रज्ञा योगाङ्गानुष्ठानात् अशुद्धिक्षये ज्ञानदीप्तिरा विवेकख्यातेः यमनियम आसनप्राणायाम प्रत्याहारधारण ध्यानसमाधयो अष्टावङ्गानि अहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रह यमाः जातिदेश कालसमय अविच्छिन्नाः सार्वभौम महाव्रतं शौचसन्तोष तपस्वाध्याय ईश्वरप्रणिधानानि नियमाः वितर्कबाधने प्रतिपक्षभावनं वितर्क हिंसादयः कृतकारिता अनुमोदिता लोभक्रोध मोहपूर्वक मृदुमध्या अधिमात्र दुःखज्ञान अनन्तफल इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्यप्रतिष्ठायां क्रियाफल आश्रयत्वम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानं ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः अपरिग्रह स्थैर्ये जन्मकथान्त संबोधः शौचात् स्वाङ्गजिगुप्सा परैरसंसर्गः सत्त्वशुद्धि सौमनस्य एकाग्र इन्द्रियजय आत्मदर्शन योग्यत्वानि च सन्तोषात् अनुत्तम सुखलाभः कायेन्द्रियसिद्धिरशुद्धिक्षयात् तपसः स्वाध्यायात् इष्टदेवता संप्रयोगः समाधिसिद्धिर् ईश्वरप्रणिधानात् स्थिरसुखमासनं प्रयत्नशैथिल्य अनन्त समापत्तिभ्यां ततो द्वन्द्व अनभिघातः तस्मिन् सति श्वास प्रश्वासयोर्गतिविच्छेदः प्राणायामः बाह्याभ्यन्तर स्तम्भवृत्तिर्देशकाल संख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तर विषयाक्षेपी चतुर्थः ततः क्षीयते प्रकाशावरणं धारणासु च योग्यता मनसः
स्वविषया संप्रयोगे चित्तस्वरूप अनुकार इवेन्द्रियाणां प्रत्याहारः ततः परम वश्येन्द्रियाणाम् इति साधनपादः।